सकः कीर्तिश्च मणिना सह प्रादरभूतो राष्ट्रेऽस्मिन् कीर्तिमिद्यं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीनाशयाम्यहम् अभूतिमसमृद्धिं च सर्वाणि निर्मलविग्रहान् गन्धद्वाराङ्गुरादर्शां नित्यपुष्टां गरीषणीम् ईश्वरीं सर्वभूतानां तामिहोपभये श्रियाम् मनसः काममाकोचें वाचा सत्यमसीमहि पशूनां रूपमन्यस्या मयि श्रीसृजां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपश्रियन्तु सिद्धानि चिक्ले तव समे गृहे निज देवी मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावहराजवेदो लक्ष्मीं हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं